Hello everyone. Today let's see English translation of द्वितीयः पाठः अव्ययमाला. First verse. श्रोतुं कर्णो वक्तुमास्यं सुहास्यं घ्रातुं घ्राणं पादयुग्मं विहर्तुं द्रष्टुं नेत्रे हस्तयुग्मं च दातुं ध्यातुं चित्तं येन सृष्टं स पातु. संधीस. वक्तुमास्यं वक्तुं प्लस आस्यं. अन्वयः येन श्रोतुं कर्णौ वक्तुं सुहास्यं आस्यं घ्रातुं घ्राणं विहर्तुं पादयुग्मं द्रष्टुं नेत्रे दातुं हस्तयुग्मं ध्यातुं च चित्तं सृष्टं सः पातु. Now English translation. May he, means the God, protect us who has created 2 ears to hear, smiling face to speak, a nose to smell, a pair of feet to move around, 2 eyes to see, a pair of hands to give, and a mind to think. Second verse. गुणाः कुर्वन्ति दूतत्वं दूरेऽपि वसतां सतां केतकी गन्धमाघ्राय स्वयमायान्ति षट्पदाः. संधीस्. दूरेऽपि दूरे प्लस अपि केतकी गन्धमाघ्राय केतकी गन्धं प्लस आघ्राय स्वयमायान्ति स्वयं प्लस आयान्ति. अन्वयः दूरे वसताम् अपि सतां गुणाः दूतत्वं कुर्वन्ति षट्पदाः केतकी गन्धम् आघ्राय स्वयम् आयान्ति. English translation. Virtues become the messengers of the virtuous, though living far away, just as having smelt the fragrance of ketaki flower, the bees themselves come to it. Third verse. भुक्त्वा तृणानि शुष्काणि पीत्वा तोयं जलाशयात् दुग्धं यच्छन्ति लोकेभ्यो धेनवो लोकमातरः. अन्वयः धेनवः शुष्काणि तृणानि भुक्त्वा जलाशयात् तोयं पीत्वा लोकेभ्यः दुग्धं यच्छन्ति लोकमातरः. English translation. Cows, who are indeed the mother of the world, give milk to people after eating dry grass and drinking water from the pond. Fourth verse. कृत्वा परसन्तापं गत्वा खलमन्दिरम् अनुत्सृज्य सतां वर्त्मा यत् स्वल्पमपि तद्बहु. संधीस्. यत् स्वल्पमपि यत् प्लस स्वल्पं प्लस अपि. अन्वयः परसन्तापं न कृत्वा खलमन्दिरं न गत्वा सतां वर्त्म न उत्सृज्य यत् स्वल्पमपि तद्बहु. English translation. Even the little which is obtained without troubling others, without going to house of the wicked to ask for something, without living up the good path, is worth much. Fifth verse. यस्य षष्ठी चतुर्थी च विहस्य च विहाय च अहं कथं द्वितीया स्यात् द्वितीया स्यामहं कथं. संधिस्. स्यामहं स्याम प्लस अहम्. अन्वयः यस्य कृते विहस्य इति षष्ठी विहाय चतुर्थी अहं कथं च द्वितीया स्यात् अहं द्वितीया पत्नीं कथं स्याम. Translation. How can I become the wife of a person for whom the word vihasya is shashti vibhakti, vihaya is chaturthi vibhakti, and aham and katham are dvitiya vibhakti. Sixth verse. प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्याः
विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धमुत्तमजनान् परित्यजन्ति. संधीस पुनरपि पुनः प्लस अपि प्रारब्धमुत्तमजनाः प्रारब्धम प्लस उत्तमजनाः अन्वयः विघ्नभयेन खलु नीचैः कार्यं न प्रारभ्यते कार्यं प्रारभ्य विघ्नविहताः मध्याः विरमन्ति विघ्नैः पुनः पुनः प्रतिहन्यमानाः अपि उत्तमजनाः प्रारब्धं कार्यं न परित्यजन्ति. English translation: The inferior do not start a task due to the fear to face difficulties in the way. The ordinary people start the work but leave it halfway due to face difficulties. But the superior do not give up the task started though they face difficulties in their way again and again. 7th verse. स्थानभ्रष्टा न शोभन्ते दन्ताः केशानखानराः इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत्. अन्वयः स्थानभ्रष्टाः दन्ताः केशाः नखाः नराः च न शोभन्ते इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत्. English translation: Teeth, hair, nails and people removed from their place do not look good. By knowing this in mind, a wise person should not give up his place. 8th verse. दैवमेवेति संचिन्त्य न स्वोद्योगं नरस्त्यजेत् अनुद्यमेन कस्तैलं तिलेभ्य प्राप्तुमर्हति. संधीस दैवमेवेति दैवम प्लस एव प्लस इति नरस्त्यजेत् नरः प्लस त्यजेत् कस्तैलं कः प्लस तैलं प्राप्तुमर्हति प्राप्तुं प्लस अर्हति. अन्वयः दैवम् एव इति संचिन्त्य नरः स्वोद्योगं न त्यजेत् अनुद्यमेन तिलेभ्यः तैलं कः प्राप्तुमर्हति. English translation: Man should not give up his own effort thinking that destiny is the only thing. Who can obtain oil from sesame seeds without crushing them? In this way, we have seen English translation of this Avyayamala. Now for upcoming videos, don't forget to subscribe this channel. Thank you.